वीरः हनुमान् वालिवधः। कण्ठे गजपुष्पलतां धृतवान् सुग्रीवः श्रीरामस्य वचने दृढं विश्वस्य पुनरपि किष्किन्धाम् उद्दिश्य प्रस्थितवान्। रामेण धृताः धनुर्बाणादयः तस्य उत्साहं वर्धयन्ति स्म। सुग्रीवं लक्ष्मणः, हनुमान्, नलः, नीलः, तारः इत्यादयः अन्ये केचन वानरवीराः च अनुसृतवन्तः आसन्। तेषां सर्वेषां पृष्ठतः रामः आगच्छन् आसीत्। मार्गे सान्द्रैः वृक्षैः युक्तं किञ्चन अरण्यं दृष्टम्। तत्र बहवः वृक्षाः दग्धप्रायाः आसन्। मृगपक्षिणां सञ्चारः तत्र न दृश्यते स्म। एतत् दृष्ट्वा रामः सुग्रीवं पृष्टवान्, किमर्थम् एवम् इति। तदा सुग्रीवः उक्तवान्, पूर्वम् अत्र कश्चन आश्रमः आसीत्। आश्रमं परितः फलयुक्ताः वृक्षाः, पुष्पयुक्ताः लताः च आसन्। आश्रमे स्थिताः सप्तजननाम्नाख्याताः ऋषयः तपःप्रभावेण सशरीरं स्वर्गं गताः। एतं प्रदेशं यः प्रविशति सः न प्रत्यागच्छति, अतः इदानीम् अत्र कोऽपि अन्तः न गच्छति। पशुपक्षिणः अपि अतः एव अत्र न सञ्चरन्ति। एतस्मात् अरण्यात् तदा तदा अप्सरस्त्रीणां नाट्यध्वनिः, गानं च श्रूयते। विविधाः सुगन्धाः अपि अरण्यात् निर्गच्छन्ति। एतस्मिन् अरण्ये त्रेताग्निः सदा ज्वलति। अतः एव अत्र सर्वे वृक्षाः दग्धाः इव दृश्यन्ते। रामः लक्ष्मणः च सप्तजनानां तपश्शक्तिं स्मरन्तौ क्षणकालं तत्रैव स्थित्वा तान् मनसा नमस्कृत्य अग्रे गतवन्तौ। किष्किन्धां प्राप्य इतरैः सह वृक्षाणां मध्ये निलीय स्थितवन्तौ च। सुग्रीवः इतोऽपि अग्रे गत्वा उच्चैः शब्दं कुर्वन् वालिनं युद्धार्थम् आहूतवान्। वालिनम् आहूय सः रामम् उक्तवान्, मित्र, एतस्मिन् सन्दर्भे दीर्घकालं यावत् युद्धं कर्तुं मम सामर्थ्यं नास्ति। अतः अग्रजं शीघ्रम् अभिजानन् भवान् अविलम्बेन बाणप्रयोगं करोतु कृपया इति। इदानीं भवतः अभिज्ञानं सुलभम्, अतः वालिनः अभिज्ञाने अपि न क्लेशः। एकेनैव बाणप्रहारेण अहं वालिनः संहारं करिष्यामि। मम सामर्थ्यं तु भवता प्रत्यक्षं दृष्टम् एव, अतः भीतिः सन्देहः वा मास्तु भवतः। सत्यवचनपरिपालकेन मया कदापि असत्यं न उक्तं, न उच्यते वा। अतः मयि विश्वस्य भवान् निश्शङ्कम् अग्रे गन्तुम् अर्हति इति उक्तवान् रामः। एतेन वचनेन सन्तुष्टः सुग्रीवः पुनरपि महता शब्देन वालिनं युद्धार्थम् आहूतवान्। पुनः पुनः वीरगर्जनं कृतवान् च। अन्तःपुरे स्थितः वाली सुग्रीवस्य एतद् गर्जनं श्रुतवान्। मम दर्शनमात्रात् अपि भीतिं प्राप्नुवतः सुग्रीवस्य एतावद्धैर्यं कथम्? मरणे सन्निहिते कदाचित् विपरीता बुद्धिः उत्पद्यते इति प्राचीनाः वदन्ति। सुग्रीवस्य अपि तादृशी एव स्थितिः स्यात् इति आलोचितवान् वाली तत्क्षणे एव युद्धार्थं प्रस्थितवान्। एवं त्वरया गच्छन्तं वालिनं स्थगयित्वा उक्तवती तारा, आर्य, सुग्रीवेण सह युद्धार्थं किं रात्रौ एव गन्तव्यम्? सूर्योदयस्य अनन्तरं गतं चेत् अलं खलु? यः घोरं प्रहारं प्राप्य पलायितवान् सः अल्पेन एव कालेन युद्धार्थम् आगच्छति इत्यस्य कः अर्थः? कस्यापि परमसमर्थस्य साहाय्यम् अस्ति इत्येव खलु? अतः विचिन्त्य पदं स्थापयतु इति वदन्ती अस्मि अहम्। यस्य कस्यापि वा साहाय्यं सुग्रीवस्य भवतु तम् अहं जेष्यामि एव इति सामर्थ्यमदः मास्तु भवतः। सुग्रीवः तीक्ष्णमतिः,
सम्यक् विचिन्त्य एव सः युद्धार्थम् आगतः अस्ति इति मम अभिप्रायः। भवदपेक्षया अपि अधिकसामर्थ्यवतः स्नेहं प्राप्य एव सः कार्यप्रवृत्तः अस्ति। अरण्यं गतेन अङ्गदेन एका विशिष्टा वार्ता आनीता। दशरथपुत्रौ रामलक्ष्मणौ ऋष्यमुखपर्वतम् आगतवन्तौ इति श्रूयते। महाबलशालिनोः तयोः सख्यं प्राप्तम् अस्ति सुग्रीवेण। रामः तु विराधखरदूषणादीन् मारितवान् इति श्रुतम्, अतः तस्य पराक्रमः अद्वितीयः एव स्यात् इति। वाली मौनं सर्वं शृण्वन् अस्ति। तदा तारा पुनः उक्तवती, रामस्य विरोधः न श्रेयस्करः, अतः सुग्रीवस्य पुरतः मैत्रीप्रस्तावं करोतु, तं पुनरपि युवराजं करोतु। सः न परकीयः खलु, सः भवतः सहोदरः। पूर्वापरम् आलोच्य भाविहितं विचिन्त्य अहं वदन्ती अस्मि। सावधानं श्रवणेन भवान् अपि मम आशयं ज्ञातुं शक्नोति इति। किन्तु युद्धार्थं सन्नद्धाः वालिने तारायाः एतानि वचनानि सर्वथा न अरोचन्त। सः ताराम् एव उक्तवान्, तत्र सुग्रीवे युद्धार्थं माम् आह्वयति सति अहं मौनं तिष्ठेयम् इति अभिलषति वा भवति? भीरुः भवति। वीरस्य युद्धात् प्रतिनिर्वर्तनं नाम मरणात् अपि अतिरिच्यते। अतः मया युद्धार्थं गन्तव्यम् एव। धर्मभीरुः रामः निरपराधिनं मां मारयितुं प्रयत्नं न कुर्यात् एव। अतः अस्थाने भीतिः मास्तु भवत्याः। यदि युद्धदर्शने भवत्याः भीतिः तर्हि भवती अत्रैव तिष्ठतु। अहं सुग्रीवं न मारयामि, अपि तु तस्य मदम् अपनयामि। इतः परं सः दुष्टः सुग्रीवः जन्मनि कदापि मया सह युद्धं यथा न चिन्तयेत् तथा करिष्यामि इति। अनन्योपाया तारा वालिनं प्रदक्षिणीकृत्य जयप्रदान् मन्त्रान् पठित्वा सखीभिः सह तम् अनुसृतवती। अनन्तरं वाली युद्धार्थं सन्नद्धं सुग्रीवं दृष्टवान्। सुग्रीवस्य दर्शनमात्रेण तस्य कोपः चतुर्गुणितं प्रवृद्धः। सः कटिं बद्ध्वा मुष्टिं प्रदर्शयन् अग्रे आगतवान्। सुग्रीवः अपि मुष्टिम् उन्नीय कानिचन पदानि अग्रे स्थापितवान्। एतेन पर्वतः पर्वतेन घट्टितः इव अभवत्। वाली सुग्रीवयोः घोरं युद्धम् आरब्धम्। सुग्रीवः सालवृक्षम् उन्मूल्य तेन वालिनं प्रहृतवान्। एतेन क्रुद्धः वाली प्रतिहारं दत्तवान्। किञ्चित् कालम् उभयोः समप्राबल्यं दृश्यते स्म। अनन्तरकाले सुग्रीवस्य बलं क्षीणं जातम्। सुग्रीवः रामस्य बाणप्रयोगं प्रतीक्षमाणः कष्टेन दीर्घं निश्वसिति। रामः अपि योग्यं समयं प्रतीक्षमाणः आसीत्। सुग्रीवस्य बलं क्षीणं जातम् अस्ति इति ज्ञातं तेन। इतः परम् अपि यदि विलम्बः क्रियेत तर्हि अनर्थः स्यात् इति आलोच्य रामः बाणं धनुषि संयोज्य वालिनं लक्ष्यीकृत्य प्रयुक्तवान्। स च बाणः शब्दं कुर्वन् वेगेन गतः वालिनः हृदये लग्नः च। बाणप्रहारात् छिन्नः वृक्षः इव वाली आक्रन्दनं कुर्वन् अधः पतितवान्। इन्द्रेण दत्ता काञ्चनमाला कण्ठे आसीत् इत्यतः वालिनः प्राणाः झटिति न निर्गताः। सः हस्तौ पादौ च इतस्ततः वेगेन चालयति। दृष्टिं परितः प्रसारयन् बाणप्रयोक्तारम् अन्विष्यति। तावता लक्ष्मणसमेतः रामः तत्र आगतः। रामं दृष्ट्वा वाली एवम् उक्तवान्, राम, दशरथमहाराजस्य पुत्रः सन् सद्गुणसम्पन्नः इति कीर्त्या विलसन् भवान् एवं कर्तुम् अर्हति वा? अहं यदा अन्येन सह युद्धं कुर्वन् आसम् तदा भवान् मां बाणेन प्रहृतवान्। एवं कुर्वता भवता किं साधितम्? भवान् मां मारयितुं प्रयतमानः अस्ति इत्येव न ज्ञातं मया। राज्ञे,
चित्तशुद्धिः, इन्द्रियनिग्रहः, सहना, सत्यवादिता, धर्मपरता, पराक्रमः, न्यायप्रियता, सदाचारः च भवेयुः इति प्राज्ञाः वदन्ति। भवति अपि एते गुणाः स्युः इति विश्वस्य तारया निषिध्यमानः अपि अहं युद्धार्थम् आगतः। भवान् एवं दुष्टबुद्धिमान् पापाचाररतः लोकवञ्चकः च स्यात् इति सर्वथा न तर्कितम् आसीत्। मया भवद्विषये भवद्देशविषये वा किमपि अपराधं वा भवतः अपमाननं कृतं वा भवन्तं युद्धार्थम् आहूतवान् आसं वा न खलु? तथापि मां बाणेन प्रहृतवान् भवान्। तत्रापि निलीय स्थित्वा किं विरोचितं कृत्यं वा एतत्? भावी राजा भवान् एव एवम् अधर्मम् आचरति चेत् लोके धर्मः कथं वा तिष्ठेत्? कुटिलः पापी च भवान् कथं वा इक्ष्वाकुकुले जातः? केनचित् एवं किमर्थं कृतम् इति पृष्टः भवान् आत्मानं कथं वा समर्थयिष्यति? यदि पराक्रमः प्रदर्शनीयः इति विचारः स्यात् तर्हि मम सम्मुखम् आगन्तव्यम् आसीत्। यदि भवता तथा कृतं स्यात् तर्हि एतावता यमपुरी दृष्टा स्यात्। सीताम् अन्वेष्टुं येषः सर्वोऽपि प्रयत्नः इति अस्ति चेत् अहं वक्तव्यः आसं भवता। क्षणमात्रेण सीतां भवतः पुरतः आनीय स्थापयेयम्। केनापि उपायेन किष्किन्धासिंहासनम् आरोढव्यम् इति चिन्तयता मदनुजेन सुग्रीवेण मम मारणं यत् चिन्तितं तत् तर्कसहं स्यात्। किन्तु भवता निलीय अहं प्रहृतः यत् तत्तु सर्वथा असमर्थनीयम् अन्याय्यं च इति। एवम् उक्त्वा क्रमशः मूर्च्छवस्थोन्मुखं वालिनम् उक्तवान् रामः। वालिन्, धर्मसूक्ष्मम् अजानन् भवान् माम् एवं निन्दन् अस्ति। समग्रं भूमण्डलम् इक्ष्वाकूणां राज्यं तस्य राजा भरतः। भरतस्य आदेशस्य अनुसराम् अहं धर्मं रक्षन् अरण्ये सञ्चरन् अस्मि। भवान् धर्ममार्गात् च्युतः। निरपराधी अनुजः भवता राज्यात् निष्कासितः। तस्य पत्नी स्वाधीनीकृता। अतः एव एतादृशं दण्डनं प्राप्तं भवता। लक्ष्मणः यथा मम प्रियतरः तथा शरणं गतः सुग्रीवः अपि। स्नेहार्थम् अपि मया एतत् कार्यं कृतम्। भवन्तं मारयता मया कोऽपि अधर्मः न कृतः। भवान् कश्चन शाखामृगः। येन क्रमेण राजाभिः वन्यमृगाः मार्यन्ते तेनैव क्रमेण मया भवान् मारितः। राज्ञां येषः व्यवहारः धर्मविरुद्धः कदापि न। अतः मया अनुचितं किमपि न कृतम् इति। प्राणत्यागात् पूर्वं वाली रामं पुनः उक्तवान्। मरणप्राप्तिविषये मम चिन्ता नास्ति। तारायाः विषये, राज्यस्य, बान्धवानां विषये वापि चिन्ता नास्ति। मम महती चिन्ता अङ्गदविषये एव। मम प्रीतिपात्रं सः मम वियोगात् सः नितरां दुःखितः भविष्यति। सः भवता एव रक्षणीयः। सुग्रीवाभिन्नतया भवता द्रष्टव्यः सः। मद्विषयकेन कोपेन सुग्रीवः तारां यथा न पीडयेत् तथा व्यवस्था अपि करणीया भवता। राम, भवती विश्वस्य अहं परलोकं गच्छन् अस्मि। सुग्रीवादयः सर्वे वानरप्रमुखाः न्याय्येन मार्गेण यथा गच्छेयुः तथा द्रष्टव्यं भवता इति। भवतः वचनम् अक्षरशः पालयिष्यामि इति अङ्गीकारं प्रदर्शितवान् रामः। वाली विसञ्ज्ञः जातः। एतावता वालिना प्राप्ता दुर्गतिः तारया ज्ञाता। सा अश्रुधारां वाहयन्ती पुत्रेण सह किष्किन्धातः बहिः आगतवती। मार्गे केचन वानरवीराः अभिमुखम् आगत्य ताम् उक्तवन्तः, भवती प्रतिगच्छतु, अङ्गदस्य रक्षणविषये चिन्तयतु। रामरूपेण आगतः मृत्युः वालिनः प्राणान् नयन् अस्ति।
नगरस्य सर्वाणि द्वाराणि पिधाय अविलम्बेन अङ्गदं पट्टाभिषिक्तं करोतु, अन्यथा किष्किन्धायां भवत्याः आश्रयः न भवेत्। शत्रुवानराः आगत्य सर्वं वशीकुर्युः। ततः पूर्वं प्रतिबन्धकोपायः चिन्तनीयः भवत्या इति। एतत् श्रुत्वा तारा, मम पतिः एव परलोकं गतः, एवं स्थिते किं राज्येन, किं पुत्रेण, किम् एतेन शरीरेण, येन मार्गेण वाली गतः तम् एव मार्गम् अहम् अपि अनुसरिष्यामि इति उक्त्वा विकीर्णकेशा सा उरस्ताडनपूर्वकं रोदनं कुर्वती वालिसमीपं गतवती। भूमौ पतितं बाणेन विधं वालिनं पार्श्वे स्थितौ रामलक्ष्मणौ च क्षणकालं दृष्टवती सा। अनन्तरं पतितं वालिनम् आलिङ्ग्य उच्चैः आक्रन्दनं कृतवती। तारायाः अङ्गदस्य च दुःखं दृष्टवतः सुग्रीवस्य दुःखम् अपि उद्गतम्। हनुमान् तारायाः समीपं गत्वा बहुविधानि सान्त्वनवचनानि उक्तवान्। तारादेवी, जातस्य मरणं धृतम् इति भवती जानाति एव, अतः मृतस्य विषये एवं रोदनं न उचितम्। आशाकेन्द्रस्य पुत्रस्य अङ्गदस्य योगक्षेमविषये भवत्या इदानीं चिन्तनीयम्। तस्य जीवनस्य मार्गदर्शिका भवती एव। वाली महान् वीरः आसीत्, अतः तेन उत्तमाः लोकाः प्राप्यन्ते इत्यत्र नास्ति संशयः। इदानीं वालिनः उत्तरक्रियायाः व्यवस्था करणीया अस्ति। अङ्गदस्य पट्टाभिषेकः अपि त्वरया करणीयः। सिंहासनम् अधिककालं यावत् राजविहीनं न तिष्ठेत्। वयं सर्वे वानराः भवत्याः आज्ञायाः पालकाः। इदानीम् अस्माभिः किं करणीयम् इति आज्ञापनीयं भवत्या इति। हनुमतः वचनानि श्रुत्वा गद्गदस्वरेण उक्तवती तारा, आञ्जनेय, भवता यानि कार्याणि उक्तानि तानि मया करणीयानि न, अपि तु सुग्रीवेण। अतः एतानि कार्याणि तं वदतु। वालिवियोगतः अहं जीवच्छवः अस्मि। वालिनः अनुसरणं मम कर्तव्यम् इति अनुवर्तते।